अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितुर्दुरितानि परासुव यद्भद्रं तन्म आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिर्हर्दिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे पञ्चषष्टितमः पाठः गतपाठः प्रवृत्तः। तत्र आदौ तावत् अस्माभिः सूत्रं पठितं गमः क्वौ इति। गम इति यः धातुः तस्य अनुनासिकस्य मकारस्य लोपः भवति यदा तस्मात् परतः क्वि इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। ततः अङ्गं गच्छति इत्यर्थे अङ्गगत् इति रूपं वयं तत्र साधितवन्तः। ततः अत्र वार्तिकं किञ्चन पठितं गमादीनामिति वक्तव्यं। नाम गमः एव अनुनासिकस्य लोपः इति न। प्रयोगानुरोधेन केचन अन्येऽपि धातवः सन्ति तन् यं नम् इत्यादयः तेषामपि अनुनासिकस्य लोपः भवतु इति तत्र उक्तम्। अतः तत्र अस्माभिः उदाहरणानि पुरी तत् पुरीं तनोति इत्यर्थे पुरी तत् इति रूपं साधितं। ततः संयच्छति इति अर्थे संयत इति उदाहरणं साधितं। ततः सुनमति इत्यर्थे सुनत् इति उदाहरणं साधितम् अनुनासिकस्य लोपेन तुगागमेन च। तदनन्तरं मान्यः ऊचगमादीनामिति वक्तव्यं लोपश्च इति तत्र वार्तिकं पठितं। नाम गमादयः ये धातवः उक्ताः तेषाम् उपधावर्णस्य स्थाने उ इति आदेशः भवति। अनुनासिकस्य लोपः अपि कथनीयः इति। अतः तत्र रूपं साधितमस्माभिः अग्रे गच्छति इत्यर्थे अग्रे गूः अग्रे भ्राम्यति भ्रमति वा इत्यर्थे अग्रे भ्रूः इति रूपद्वयं तत्र साधितम्। एतावान् विषयः गते पाठे चर्चितः आसीत्। एषः पञ्चषष्टितमः पाठः प्रवृत्तः अभूत्। अधुना तावत् षड्षष्टितमः पाठः अस्माकं क्रमे आरब्धः भवति। मन्ये गते पाठे चर्चितः विषयः भवतां स्पष्टः स्यात्। अतः अग्रिमं सूत्रम् अधुना पठामः। सूत्रं वर्तते स्थः कच इति। सूत्रे स्थः इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। स्था इति आकारान्तस्य पञ्चमी विभक्तेः एकवचनान्तं स्थः इति भवति। यथा विश्वपा एतस्य विश्वपः इति भवति तद्वत्। क इति प्रथमान्तम् अस्ति परन्तु प्रथमा अत्र लुप्ता वर्तते। लुप्तप्रथमान्तं पदम् लुप्तप्रथमाकं पदम् एतद् भवति। च एतत्तु अव्ययं भवति। धातोः प्रत्ययः परश्चैते अधिकाराः अत्र सम्बद्धाः भवन्ति। सुपि स्थः इत्यतः सुपि इत्यनुवर्तते।
कुच्च इत्यतः क्विप् इति अनुवर्तते। अपि च तत्र सत्सु दुषद्रुह युजविदभिदच्छदजनीराजामुपसर्गेऽपि क्विप् इति सूत्रतः अनुपसर्गेऽपि इति पदमपि अनुवर्तते। सम् तर्हि अनुपसर्गे अपि इति यत् पदद्वयम् अनुवृत्तं तत्र अपि द्वारा उपसर्गः इति उपपदमपि गृह्यते, उपसर्गभिन्नम् उपपदमपि गृह्यते। अतएव सूत्रार्थं पश्यन्तु। उपसर्गे अनुपसर्गे च, नाम उपसर्गः यदा भवति, उपसर्गः यदा न भवति, उपसर्गभिन्नः यदा उपपदभूतः भवति। सुबन्ते उपपदे स्था धातोः कप् प्रत्ययः स्यात्। स्था इत्यस्मात् धातोः कप् इति प्रत्ययः भवति। सूत्रे चग्रहणमपि अस्ति, अतः क्विप् अपि अत्र स्वीक्रियते। क्विप् च इति फलितं, नाम क्विप् अपि भवति। कप् प्रत्ययः क्विप् प्रत्ययः एतत् प्रत्ययद्वयम् अत्र भवति इति भावः। इति सूत्रस्य अर्थः। अत्र तु मूले तु शेषपूर्णेन अर्थः उक्तः। चात् क्विप् नाम सूत्रे चग्रहणेन क्विपः अपि स्वीकारः अत्र भवति। एवञ्च प्रत्ययद्वय निवेशः अत्र भवति। कप् प्रत्ययोऽपि क्विप् प्रत्ययोऽपि अत्र भवति इति अत्र अवगन्तव्यम्। द्वे रूपे अत्र साधनीये, संस्थः संस्थाः इति। पश्यन्तु, व्याख्याता कथयति शम् इति अव्ययम्। आचार्य, आम् आं अत्र महोदय। के के विभक्तित्थम् अत्र दत्तमस्ति खलु? किं दत्तम्? इत्युक्ते किं कः अर्थः? कुत्र माने व्याख्यानं वा? अत्र एव अत्र अत्र स्तः बालमनोरमायां हा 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 बालमनोरमा अत्र अस्ति हा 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 हा। तदेव क इति अविभक्तिकं, तदेव मया यदुक्तं। नाम अत्र अस्तु यत्र लुप्तप्रथमाकम् अस्ति, अत्र न विद्यते विभक्तिः यस्य, अथवा अविद्यमानविभक्तिः यस्य, सः तत् अविभक्तिकं। नाम क इत्यत्र विभक्तिः न दृश्यते खलु। ओ एतादृशं पठनीयं। क इति हाँ, अव्य अविभक्तिकम् इति आम् आम्। पठनीयं खलु? हाँ, अविभक्तिकम् अथवा लुप्तप्रथमाकम्, अतः अस्तु अस्तु लुप्तविभक्तिकं, नाम यत्र विभक्तिः लुप्ता भवति, विभक्तिः अत्र न दृश्यते इति भावः। धन्यवादः। आम्। यथा आरम्भात् एतादृशानि सूत्राणि वयं पश्यन्तः स्मः, यत्र विभक्तेः लोपं सूत्रकारः करोति, यथा इति अस्ति इत्यादीनि यथा सूत्राणि सन्ति तथा। चात् क्विप् इति तु उक्तम्। अस्तु, तर्हि पश्यन्तु, संस्थः संस्थाः रूपद्वयं साधनीयं। प्रथमाविभक्तेः एकवचनं वदति शम् इति अव्ययम् तत्र सुखार्थे भवति, सुखे। तत्पूर्वात् स्था धातोः कप्रत्यये आतो लोपः इति। हम्म? नाम सुखं तिष्ठति, कथं विग्रहः करणीयः? सुखं वस्तुतः विग्रहः तु एवमेव करणीयः। शं तिष्ठति, शं नाम सुखं, नाम सुखपूर्वकं तिष्ठति यः, सः, यस्य कृते क्लेशः नास्ति, तादृशः तत्र संस्थः भवति इति। तर्हि शम् इति मकारान्ते उपपदे, उपसर्गभिन्ने उपपदे स्था धातोः स्थः कच इत्यनेन कप्रत्ययः कृतः। शं स्था का, का एतस्य अवशिष्यते, ककारस्य इति संज्ञा भवति। आतोलोप इति च इत्यनेन सूत्रेण अजादि ङिति प्रत्यये परतः धातोः आकारस्य लोपः भवति। अतः शं स्थ अ मोनुस्वारः इत्यनेन मकारस्य लोपः। शं स्थ अ संस्था, ततः विभक्तिकार्ये कृते संस्थः इति प्रयोगः अत्र सिद्धः भवति इति अत्र ज्ञातव्यम्। एतत्तु अस्माभिः कप्रत्ययपक्षे
साधितं रामशब्दवत् अस्य रूपाणि भविष्यन्ति संस्थः संस्थौ संस्थाः इत्यादीनि। इदानीं यस्मिन् पक्षे तत्र क्विप् भवति तस्मिन् पक्षे किं रूपं भवति तदुक्तं संस्थाः। तर्हि अत्रापि शं तिष्ठति इत्येव विग्रहः, तदेव उपपदं, स एव धातुः, प्रत्ययः भिन्नः अस्ति, प्रत्ययः अस्ति क्विप्। क्विपः तु सर्वलोपः भवति इति वयं जानीमः। अतः शं स्था इति स्थितिः जायते, क्विपः सर्वलोपात् परं शं स्था इति स्थिते आतो लोप इति च इति न सम्भवति, यतः तदर्थम् अजादिप्रत्ययः एव परतः अपेक्षितः ङित्। क्विप् तु कित् अस्ति परन्तु अजादिः नास्ति, अस्य तु सर्वलोपः भवति। प्रत्ययलक्षणं भवति चेदपि अजादित्वं न सम्भवति, अतः अत्र धातु क्विपः पक्षे धातोः आकारः तथैव तिष्ठति यथा अस्ति। अथ संस्था इति आकारान्तः शब्दः भवति, तर्हि पुल्लिङ्गे यथा रूपाणि भवन्ति तद्वदेव अस्यापि रूपाणि भवन्ति। यथा विश्वपा शब्दस्य संस्था विश्वपाः विश्वपौ विश्वपाः इति यथा, तद्वत् संस्थाः संस्थौ संस्थाः इमानि रूपाणि अत्र भवन्ति अवगन्तव्यानि इति अस्ति मन्यः। तर्हि एतद् उदाहरणद्वयं कप् प्रत्ययपक्षे क्विप् प्रत्ययपक्षे च स्पष्टं खलु मान्यः? आम् आचार्य, आम् स्पष्टम्। स- ततः अग्रे अत्र सूत्रं वर्तते, शमिधातु न, अग्रे अत्र कश्चन विचारः वर्तते, नाम संस्थः संस्थाः इति एतस्य रूपस्य साधनाय तत्र अस्य सूत्रस्य अपेक्षा का, कस्य सूत्रस्य, स्थः कच, किमर्थमिति चेत् क्विप् प्रत्ययपक्षे संस्थाः इति रूपं साधितं खलु, सः क्विप् प्रत्ययः तु क्विप् च इत्यनेन सूत्रेणैव सम्भवति अत्र। अतः अनेन सूत्रेण तत्र क्विप् किमर्थं करणीयम्? पुनः संस्थः इत्यत्र कप् प्रत्ययः एव खलु अपेक्षितः, सः कप् प्रत्ययस्तु आतोनुपसर्गे कः इत्यनेन सूत्रेण एव खलु सम्भवति। आकारान्तात् धातोः अनुपसर्गे सति कप् प्रत्ययः भवति इति तस्य अर्थः। कम्बलदः गोदः इत्यादीनि रूपाणि साधितानि, तर्हि तद्वदत्रापि एतद् रूपं सिद्ध्यति खलु। अतः पूर्वं विद्यमानाभ्यां क्विप् च आतो लो आतोनुपसर्गे आतोनुपसर्गे इति च आभ्यां सूत्राभ्यामेव रूपद्वयस्य सिद्धिः भवति। तर्हि स्थः कच इति सूत्रस्य अपेक्षा का अस्ति, आवश्यकता का अस्ति आवश्यकता अस्ति। इति अत्र पूर्वपक्षः अस्ति। पूर्वपक्षः स्पष्टः यदि, तर्हि तस्य समाधानम् अग्रे उच्यमानम् अस्ति, तत् पश्यामः। शमिधातोः शमिधातोः संज्ञायाम् इति पूर्वमेकं सूत्रमागतम् अस्ति, तेन शम्युपपदे धातोः अच् प्रत्ययः क्रियते। तर्हि कथयति, शमिधातोः इत्यचं बाधितुं सूत्रम्, नाम विशेषविधानात् तत्र शमिधातोः संज्ञायाम् इति यत् सूत्रं वर्तते तत् सूत्रं तत्र क्विपः अपि च कप् प्रत्ययस्य अपवादभूतम् अस्ति। शमि उपपदे धातोः तत्र अच् प्रत्ययः अपेक्षितः, शङ्करः इति तत्र रूपं साध्यते। अत्रापि शम् इति उपपदम् अस्ति, स्था धातुः अस्ति, पुनः अच् प्रत्ययः एव विशेषेण स्यात्। यदि अच् प्रत्ययः अत्र स्यात् तर्हि तु तत्र रूपद्वयं न लप्स्यते। शंस् तत्र संस्थः यथा शं स्था अच् अचः अ अवशिष्येत, शं स्था अ, ततः सवर्णदीर्घे सति संस्था
आकारान्तरूपाणि आकारान्तपुल्लिङ्गस्य संस्थाः संस्थौ संस्थाः इत्यादीनि रूपाणि एव भवेयुः। ह्रस्वाकारान्तरूपाणि अस्माभिः यानि साधितानि अधुना संस्थः संस्थौ संस्थाः तानि न स्युः। किमर्थम्? यथा अच् प्रत्यये परतः धातोः आकारस्य लोपः न स्यात्। केन? आतुलोप इति च इत्यनेन। किमर्थं न स्यात्? यतः अच् ङित् नास्ति। अच् अजादिः तु अस्ति, परन्तु कित्वा ङित्वा नास्ति, यः च आतोलोप इति च इत्यस्य सूत्रस्य कृते अपेक्षितः भवति। अतः तत्र अपेक्षितं तु रूपद्वयमपि। अतः तत्र अच् प्रत्ययस्य प्रवृत्तिरेव न भवतु। यतः अच् प्रत्ययः यदि जातः तर्हि क्विप् अपि न भविष्यति, अपि च तत्र कप् प्रत्ययोऽपि न भविष्यति। यतः द्वयोः अपवादः अस्ति। कः? शमिधातोः संज्ञायाम् इति। परन्तु प्रकृते क्विप् अपि अपेक्षितः, कप् प्रत्ययोऽपि अपेक्षितः। प्रकृते नाम कुत्र? संस्थः इत्यादिषु स्थाधातोः प्रसङ्गे क्विप् अपि अपेक्षितः, कप् प्रत्ययोऽपि अपेक्षितः। अतः शमिधातोः संज्ञायाम् इति सूत्रस्यापि वाधनाय तत्र एतत् सूत्रम् आरभ्यते सूत्रकारेण। किं? स्थः कजा। अतः एतत् सूत्रारम्भसामर्थ्यात् तत्र शमिधातोः संज्ञायाम् इति सूत्रस्य बाधो भवति। ततः परमत्र कप् प्रत्ययोऽपि भवति, क्विप् प्रत्ययोऽपि भवति। स्थः कच इति सूत्रेण अपेक्षितं द्विविधमपि रूपं लभ्यते, संस्थः संस्थाः इति। इति एतदर्थं तत् साक्षात् उक्तम् इति अचं बाधितुं सूत्रं न। शमिधातोः संज्ञायाम् इत्यनेन विधीयमानस्य अचः बाधः भवतु, अन्यथा तस्य प्रवृत्तिः यदि भविष्यति तर्हि तु क्विबपि न भविष्यति, कप् प्रत्ययोऽपि न भविष्यति। यतः उभयोः अपवादः शमिधातोः संज्ञायाम् इति अस्ति। अतः तस्य यदि बाधः जातः तर्हि क्विप् अपि भवितुमर्हति, कप् प्रत्ययोऽपि भवितुमर्हति, इष्टं रूपद्वयमपि लभ्यते इति अत्र तात्पर्यं मन्यः। किम् एषः विचारः अवगतो वा मन्यः? आमाचार्य, सम्यक् अवगतम्। धन्यवादः। तर्हि अग्रिमं सूत्रं वयं पश्यामः। अग्रे सूत्रमस्ति सुप्यजातौ निनिस्ताच्छील्ये इति। तत्र सुपि सप्तम्यन्तमस्ति, अजादौ सप्तम्यन्तमस्ति, णिनिः प्रथमान्तमस्ति, ताच्छील्ये इत्यपि इति सप्तम्यन्तं पदं वर्तते। समस्तपदानि अत्र सन्ति। यथा अजातौ इति समस्तपदम् अस्ति। तर्हि न जातिः अजातिः तस्याम् अजातौ इति अत्र अ, नाम विग्रहः नैतत्पुरुषपरतया अवगन्तव्यः। सः शीलम् अर्थात् स्वभावः यस्य सः तच्छीलः। हम्म? सः कः? धातोः अर्थः, यस्मात् धातोः णिनि प्रत्ययः करणीयः अस्ति। तर्हि सः धात्वर्थः शीलम् अर्थात् स्वभावः वर्तते यस्य, सः तच्छीलः भवति। तच्छीलस्य भावः ताच्छील्यम्। हम्म? भावार्थकः शञ् प्रत्ययः अत्र अस्ति। सम्यक्। धातोः प्रत्ययः परश्च एते अधिकाराः अत्र सम्बद्धाः भवन्ति। तर्हि सूत्रार्थम् एकवारं पश्यामः। अजातौ इति सुपि एतस्य विशेषणं भवति, सप्तम्यन्तम् अस्ति, अतः तदादिविधिः भवति। अजात्यर्थे सुपि नैव, तदादिविधिः न भवति। यतः एषा तु उपपदसप्तमी उपपदसप्तमी अस्ति। एषा सप्तमी परनिमित्तसप्तमी नास्ति। सम्यक्। तथापि विशेष्यविशेषणभावः तु अस्ति। विशेष्यविशेषणभावः अजात्यर्थे सुपि, अजातौ सुपि, हा, वक्तुं शक्यते। सूत्रार्थं पश्यन्तु। अजात्यर्थे सुपि नाम तादृशं सुबन्तपदं यत् सुबन्तपदं जात्यर्थं न भवेत्। न?
अजात्यर्थे एव प्रयुक्तं भवेत्। जातिः इति तस्य अर्थः न भवेत्, अजातिः इत्येव अर्थः भवेत्। नाम जातिवाचकः सः शब्दः न भवेत्। तादृशे सुबन्ते उपपदे धातोः णिनिः स्यात्, धातोः णिनि प्रत्ययो भवति। ताच्छील्ये द्योत्ये, ताच्छील्यं नाम तस्य स्वभावः इति अर्थे, तो सः शीलं यस्य तच्छीलं तस्मिन् ताच्छील्ये इति। उदाहरणेन इतोपि स्पष्टता भविष्यति। उदाहरणं तत्र प्रस्तूयते उष्णभोजी इति। तर्हि अत्र तदेव, नाम उष्णं भोक्तुं शीलमस्ति यस्य, अथवा उष्णं भुङ्क्ते तच्छीलम्। नाम उष्णं खादितुं यस्य स्वभावः शीलमस्ति, उष्णम् उष्णमेव खादामि इति यस्य स्वभावः अस्ति, तर्हि उष्णशब्दः यः अत्र वर्तते सः जातिवाचकः नास्ति, सः तु गुणवाचकः अस्ति। अस्तु अस्तु। सम्यक्। अतः उष्ण इति उपपदे भुजपालनाभ्यवहारयोः इति भुजधातोः णिनि प्रत्ययो भवति। णिनौ नकारोत्तरवर्ती इकारः उच्चारणार्थः, णकारस्य चुटु इत्यनेन संज्ञा भवति, इन् अवशिष्यते, तर्हि उष्ण भुज इन्। पुगन्तलघुपदस्य च इत्यनेन लघुपदगुणः भवति उष्ण भोज इन्, उष्ण भोजिन्। तथा विभक्तिकार्यं भवति, सुप्रत्ययः आगच्छति। शौच इत्यनेन उपधाभूतस्य इकारस्य दीर्घः भवति। उष्णभोजीन् सु हल्ङ्याभ्यो दीर्घात् सुदिस्वृत्तं हल् इत्यनेन सोः लोपः भवति। न लोपः प्राग्दिगान्तस्य इत्यनेन नकारस्यापि लोपः भवति। उष्णभोजी इति प्रथमाविभक्तेः एकवचनरूपं भवति। उष्णभोजिनौ, उष्णभोजिनः, उष्णभोजनम्, उष्णभोजनम्, उष्णभोजनः इत्यादीनि अन्यानि अपि रूपाणि अत्र सिद्धानि भवन्ति। एवमेव शीतं भुङ्क्ते इति तच्छीलं, नाम शीतं भोक्तुं केषाञ्चन स्वभावः भवति। शीतं रोचते, शीतं शीतं खादन्ति। अतः तादृशे अर्थे तत्र शीत इति जातिभिन्ने उपपदे सति तत्र भुजधातोः णिनि प्रत्यये शीतभोजी इति रूपं सिद्धं भवति इति अस्ति विषयः। उदाहरणे स्पष्टे खलु मान्यः? आम् आमाचार्य। सम्यक्। तर्हि अधुना प्रत्युदाहरणं प्रस्तौति। प्रत्युदाहरणे कश्चन विचारः अत्र अस्ति। अजातौ किम् इति। नाम अजातौ इति निषेधः उक्तः, नाम उपपदं सुबन्तं न, उपपदं जात्यर्थे प्रयुक्तं न स्यात्, जातिवाचकं न स्यात्। एतत् किमर्थम् उच्यते? एतदर्थमुच्यते यत् जातिवाचकं यदि उपपदं वर्तते तर्हि तत्र तच्छीलार्थः अस्ति चेदपि, तच्छीलार्थप्रसङ्गः अस्ति चेदपि णिनिः न भवेत्। उदाहरणाय ब्राह्मणान् आमन्त्रयिता, नाम ये ब्राह्मणाः सन्ति तेषां ब्राह्मणानां यः आमन्त्रणं करोति इति यस्य स्वभावः अस्ति, यत्किमपि कर्म गृहे भवति चेत् ब्राह्मणान् सत्कारपूर्वकं आमन्त्रयति, भोजयति, अ, इति स्वभावः अस्ति। तथापि ब्राह्मणशब्दः प्रकृते जात्यर्थे प्रयुक्तः वर्तते, जातिवाचकः वर्तते। जातिर्नाम जन्म। अतः तत्र जातेरस्त्रीविषयादयोपधातिथि स्त्रीप्रत्ययप्रकरणेऽपि जातिशब्दस्य वैयाकरणानां मतानुसारं जातिशब्दस्य महती काचित् चर्चा तत्र कृता वर्तते। तत्रापि पठिष्यामः, अथवा विस्तरज्ञानार्थं जातिविषयं विस्तरेण ज्ञातुं तत्रापि वयं पठितुं शक्नुमः। सद्यः अत्र बुद्धौ एतत् स्थापयन्तु यत् ब्राह्मणशब्दः प्रकृते जात्यर्थे प्रयुक्तः वर्तते, जातिवाचकः प्रयुक्तः वर्तते इति कारणतः ब्राह्मण इति उपपदे सति तत्र आङ् उपसर्गपूर्वकात् मन्त्रधातोः णिनिः प्रत्ययः न भवति। अन्यथा
अत्रापि ब्राह्मणा मन्त्री यथा उष्णभोजी ब्राह्मणा मन्त्रिन् इति अनिष्टे शब्दे लब्धे ब्राह्मणा मन्त्री ब्राह्मणा मन्त्रिणो ब्राह्मणा मन्त्रिणः इत्यादीनि अनिष्टानि रूपाणि भवेयुः तानि न भवेयुः इत्यतः एव तत्र उक्तम् अजातौ इति अस्य प्रत्युदाहरणस्य स्वारस्यमस्ति मान्यः किं स्पष्टं जातं मान्यः अत्र कः प्रत्ययः भवति अत्र आचार्य? प्रत्ययः अत्र पदद्वयं पृथक् पृथक् अस्ति मान्यः ब्राह्मणानाम् इति षष्ठीविभक्ते बहुवचनान्तम् आम्। आमन्त्रयिता इत्यत्र आम् उपसर्गपूर्वकात् मन्त्रिधातोः त्रिच प्रत्ययः अस्ति मान्यः णिजन्तात् त्रिच अस्तु प्रत्ययः अस्तु आमन्त्रयितृ शब्दः आमन्त्रयिता आमन्त्रयितारौ आमन्त्रयितारः एवं रूपाणि भवन्ति अतः अत्र समासप्रसङ्गः एव नास्ति पृथक् पृथक् पदद्वयम् अस्ति एतत् सम्यक् मन्ये अस्तु अस्तु आचार्य। इदानीम् अत्र प्रत्युदाहरणान्तरं प्रस्तूयते तत्प्रत्युदाहरणान्तरं किमस्ति इति चेत् कथयति ताच्छील्ये किम् ताच्छील्यमिति किमर्थम् सुप्यजातौ णिनिः इत्येव यदि एतावदेव सूत्रं यदि क्रियेत तर्हि का हानिः इति चेत् हानिः एषा यत्र ताच्छील्यं नास्ति तत्स्वभावार्थः नास्ति तत्रापि अनिष्टः णिनिः न भवेत् तत्रापि अनिष्टः णिनिः भविष्यति तन्न भवेत् एतदर्थं ताच्छील्ये उक्तम् अत एव अग्रे कथयति ताच्छील्ये किम् उष्णं भुङ्क्ते कदाचित् नाम उष्णं भुङ्क्ते नाम खादति परन्तु कदाचिदेव खादति रुग्णः जातः वा अथवा कापि समस्या जाता वा वस्तु उष्णम् उष्णं भोक्तुं तस्य आचार्य, आम् उष्णभोजी इत्युक्ते सर्वदा उष्णमेव खादति खलु? आम् आम् तस्य स्वभावः आ, तादृशः अस्तु अस्तु अस्तु। स्वभावः एव तादृशः तस्य शरीरस्य प्रकृतिः शीलं स्वभावः एव तादृशः वर्तते यत् तेन उष्णमेव भुज्यते सर्वदा कश्चन तस्य स्वभावः प्रकृतिः एव तादृशी वर्तते यत् तेन शीतमेव भुज्यते इदानीं कश्चन तु सर्वदा उष्णं न भुङ्क्ते सः तु उष्णं पुरतः अस्ति अपि यदि तर्हि अपि प्रतीक्षते तद् अनुष्णं यदा भवति अथवा सामान्यं शीतं यदा भवति ततः परं तत्र शीतीकृत्य भुङ्क्ते अतः उष्णं भुङ्क्ते कदाचित् नाम कदाचिदेव भुङ्क्ते यदि अनारोग्यम् अस्ति तत्रापि अनिच्छया भुङ्क्ते यद्यपि तस्य सः स्वभावः नास्ति अतः अत्र ताच्छील्याभावात् उष्णम् इति अ, जातिभिन्नार्थकं उपपदमस्ति चेदपि ताच्छील्याभावात् भुजधातोः णिनि प्रत्ययः अत्र नैव भवति अतः प्रकृते उष्णभोजी इति रूपं न भवति वाक्यमेव वक्तव्यं भवति उष्णं भुङ्क्ते इति भावः एवमत्र अवगन्तव्यं भवति मान्यः स्पष्टम् अस्तु अस्तु आचार्य। आम्। एवमस्ति अत्र इदानीम् अग्रे क्षन्तव्यं वृत्तिकारस्य अर्थात् काशिकाकृतः कश्चन खण्डनविचारः वर्तते एषः विचारः किञ्चित् सुदीर्घः प्रवृत्तः भवेत् अ, अत्र किञ्चित् शास्त्रार्थदृष्ट्या अपि विचारः वर्तते अतः तथापि काशिकाकारस्य एकं पूर्वपक्षम् अत्र उपस्थापयामः अद्य किं कथयति इह वृत्तिकारेण नाम वृत्तिकारः नाम अस्माकं काशिकाकारः उपसर्गभिन्ने एव सुपि णिनिः इति व्याख्याय आदौ एतावदेव पश्यामः काशिकाकारः किं कथयति सुप्यजातौ निनिस्ताच्छील्ये इत्यत्र सः किं कथयति नाम सुबन्तम् उपपदम् अजात्यर्थे सुबन्तं यत् उपपदं वर्तते तद् अजातिवाचकं सुबन्तम् उपपदम् उपसर्गभिन्नमेव भवति ओहो। उपसर्गाः अपि
जाति भिन्नाः जातिभिन्नानि उपपदानि सन्ति, उपसर्गाः अपि पदानि भवन्ति, किञ्च जातिभिन्नानि पदानि तानि भवन्ति। अतः काशिकाकारः अत्र किं कथयति, सुप्यजातौणिस्थाच्छिल्ये इत्यत्र सुबन्तं कीदृशं ग्राह्यं नाम, अजात्यर्थे विद्यमानं सुबन्तं कीदृशं ग्राह्यं नाम, तत्र उपसर्गभिन्नमेव ग्राह्यम्। उपसर्गभिन्ने एव सुपि णिनिः भवति। अतः यदा उपसर्गः न भवति तदा तत्र हा, यदा उपसर्गः उपपदभूतः विवक्षितः भवति तदा एषः णिनिः न भवति इति काशिकाकारः कथयति। इति व्याख्याय, एवं व्याख्यां कृत्वा, एवं व्याख्यां सः कल्पितवान्। ततः उपसर्गेषु तत्र उपसर्गद्वयं तस्य कृते अपेक्षितम् अस्ति। ये यस्मिन् उपपदे सति क्वचित् णिनिः अपेक्षितः, तदर्थं सः एकं वार्तिकं स्वयमेव रचितवान्। कात्यायनेन न रचितं न च पाणिनिना। पश्यन्तु, उत्प्रतिभ्यामाङि सर्तेरुपसङ्ख्यानं, नाम उद् इति उपसर्गः, प्रति इति उपसर्गः यदा भवति ततः पूर्वम् आङ् पूर्वकः यः सृ गतौ धातुः अस्ति तस्मात् णिनि प्रत्ययः वक्तव्यः इति वार्तिकं सः उक्तवान्। किमर्थम् उक्तवान्? यतोहि तस्य मनसि दृढता का अस्ति, सः किं कथयन् अस्ति इति चेत्, यत् तत्र सुप्यजातौ णिनिस्ताच्छिल्ये इत्यत्र अजातिवाचकम् उपपदं नाम उपसर्गभिन्नमेव ग्राह्यम् इति अस्ति। अत्र पश्यन्तु, एषा अस्ति काशिका। ताच्छिल्ये किम् उष्णं भुङ्क्ते कदाचित् इति सर्वम् आगतम्। इतः पश्यन्तु, सः तत्र युक्तिं किं प्रदर्शयति, सुपीति वर्तमाने पुनः सुग्रहणम् उपसर्गनिवृत्त्यर्थम्, एषः सिद्धान्तः तत्र उक्तः वर्तते। पश्यन्तु, वयं स्मः कुत्र, सुप्यजातौ णिनिस्ताच्छिल्ये इत्यत्र। तर्हि सुपिस्थः इतः पूर्वमेकं सूत्रं भवेत्। ततः एषः सुदीर्घाम् अनुवृत्तिं स्वीकरोति वा इति भाति। पश्यन्तु, स्तः गजश्च क्रव्ये च छन्दसा यदादिशभुवः नमश्च मे गर्वेषु खच ये खच अनुवृतौ चरे शमिधातोः संज्ञायां गापोषः सुपिस्थः। अत्र पश्यतु, सुपिस्थः इत्यस्य अनुवृत्तेः क्षेत्रं सुदीर्घम् अस्ति यद्यपि, पश्यन्तु अत्र अपि एतेन अष्टाध्यायी.com जनेन अपि लिखितम् अस्ति सुपि, नाम तस्य यतः अत्र विद्यमानानि सूत्राणि, नाम सुप्यजातौ इत्यतः प्राक्तनं वा परतनं वा सूत्रं, तत्र सुपि एतस्य सम्बन्धः भवति। तर्हि काशिकाकारः अत्र युक्तिं प्रदर्शयन् अस्ति, सुपीति वर्तमाने नाम अनुवृत्त्या सुपीति आगच्छति खलु सुपिस्थः इत्यतः, सा अनुवृत्तिः प्रचलन्ती एव अस्ति। तर्हि पुनः सुग्रहणं किमर्थं कृतवान् सूत्रकारः? एतदर्थं कृतवान् यत् उपसर्गाणां निवृत्तिः भवतु, केवलं सुबन्तानामेव ग्रहणं भवतु, उपसर्गभिन्नानां सुबन्तानामेव ग्रहणं भवतु इति सः कथयन् अस्ति। परन्तु अस्तु अस्तु। क्वचित् उपसर्गेषु सत्सु अपि तत्र प्रयोगाः दृश्यन्ते इति सः कथयति। तर्हि सः उत् अपि च प्रति एतदुपसर्गद्वयपूर्वकात् सृधातोः णिनि प्रत्ययं पश्यति। तदर्थम् उदाहरणं सः दत्तवान्, उदासारिण्यः स्त्रीलिङ्गे अस्ति, उदासारिणी उदासारिण्यौ उदासारिण्यः। पुल्लिङ्गे कथं भविष्यति? उदासारी उदासारिणौ उदासारिणः। उद् आङ् सृ णिनि
वृद्धिः भवति, स्त्रीस्थाने आर् इति वृद्धिः भवति, यतः णिनिः णित् वर्तते। एवं प्रत्ययासारिण्यः, प्रति आङ् सृ णिनिः, प्रत्ययासारिण्, पुनः नान्तलक्षणः ङि भवति, अ, ऋन्नेभ्यो ङीप् इत्यनेन। अतः प्रत्यासारिणी प्रत्यासारिण्यौ प्रत्यासारिण्यः इति सः कथयति। इति काशिकाकारस्य मतमस्ति, परन्तु एतत् मतं कौमुदीकारेण खण्डितं वर्तते। ह्म्? अतः अत्र भाष्यमपि पश्यामः, सुप्यजातॄणि भाष्ये यद्यपि अस्ति आदृ सुपि इति वर्तमाने पुनः सुपग्रहणं किमर्थं, समाधानभाष्यम् अनुपसर्गे इत्येवं तदभूत्, नाम उपसर्गे न भवेत्। इदं सुम् मात्रे यथा स्यात् उदासारिण्यः प्रतिसारिण्यः, महाभाष्यात् स्वीकृतवान् अस्ति। णिन्विधौ साधुकारिण्युपसङ्ख्यानम्, हा, णिन्विधौ साधुकारिण्युपसङ्ख्यानं कर्तव्यं, साधुकारी साधुदायि ब्रह्मणि वदः, ब्रह्मणि वद उपसङ्ख्यानं ब्रह्म, वादिनो वदन्ति सुप्रजाता। परन्तु मान्याः पश्यन्तु, एतत्तु विपरीतं जातं तर्हि, एतत्तु सर्वं भाष्ये अस्ति। दीक्षितः तु अत्र बहु आम् किमपि वदन् अस्ति। पश्यन्तु, दीक्षितः किं वदति, इह वृत्तिकारेण उपसर्गभिन्ने एव सुपीडिनिरिति व्याख्याय उत्प्रदाभ्यम् आङ्गैरुत्संगति पठितं, हरदत्तमाधवादिश्च तदेव अनुसृतम्, एतच्च भाष्यविरोधात् उपेक्ष्यम्। कथं भाष्यविरोधः भवति भोः, भाष्ये तु अस्ति तत्र। पुनः कथयति प्रसिद्धश्चोपसर्गः णिनिः, प्रसिद्धश्चोपसर्गेऽपि णिनिः, अस्तु तत्र नाम उपसर्गे सत्यपि णिनिः प्रसिद्धः अस्ति, तत्र तेन कानिचन उदाहरणानि उक्तानि, परन्तु तेषाम् उदाहरणानां साधनाय तु भिन्नः पन्थः अस्ति। अस्तु, एषः किं कथयति अत्र भाष्यविरोधात्, हा, सुपग्रहणम् उपसर्गग्रहणम् अनुवृत्ति निवृत्त्यर्थम्, उपसर्गे अनुसर्गे च सुबन्ते उपपदे धातोः णिनिरेव इति भाष्य उदाहृतत्वादिति भावः। उपसर्गे अनुपसर्गे च सुबन्ते उपपदे, न न न, परन्तु अदनैव तत्र पश्यामः, अनुपसर्गे इत्येव इत्येवं तदभूत्, साक्षात् उक्तमस्ति खलु भाष्यकारेण, अनुपसर्गे इत्येवं तदभूत्, उपसर्गभिन्ने उपपदे तद् भवेत् इति। इदं सुम्मात्रे स्यात् उदासारिण्यः प्रत्यासारिण्यः, तर्हि तत्र सुबन्ते उपपदे तत्र उत् अपि च प्रति, हम्म? सुपि एकक्षणं, सुपि इति वर्तमाने पुनः सुपग्रहणं किमर्थम्, अनुपसर्गे इत्येवं तदभूत्। अस्तु, इदं सुम्मात्रे यथा स्यात्, इदं किं, सुप्यजातो णिस्थाच्छील्ये नाम सुबन्ते उपपदे एव स्यात्। हम्म? तर्हि आक्षेपभाष्यम् अस्ति, एषः सिद्धान्तः नास्ति प्रायः, सुपि इति वर्तमाने पुनः सुपग्रहणं किमर्थम्, आर्तिकं निनिविधौ साधुकानुन्योपसङ्ख्यानं, निनिविधौ अस्तु, एषः तु भिन्नः विषयः। इदं सुम्मात्रे यथा स्यात् उदासारिण्यः प्रत्यासारिण्यः इति। समाधानभाष्ये किमुक्तम्, अनुपसर्गे अनुपसर्गे इत्येवं तदभूत्, नाम अनुपसर्गे सति इति समाधानत्वेन उच्यते खलु। तर्हि इदं आम् सुम्मात्रे, आचार्य। हा, अग्रे उच्यते इदं सुम्मात्रे यथा स्यात्, नाम सुबन्ते उपपदे, तद उपसर्गभूतो वा भवतु अनुपसर्गभूतो वा भवतु, तथा चेत् उद् एतस्यापि ग्रहणं कृतं, प्रति एतस्यापि ग्रहणं जातम्। आम्, भाष्यस्य भाष्यकारस्य तर्हि एतया पङ्क्त्या किम् अत्र अवगम्यते, यत् प्रकृते, हा, अनुपसर्गे नाम तत्सदृशं, तदस्ति खलु नयर्थौ द्वौ समाख्यातौ, हा, तद्भिन्नं तत्सदृशम्, अनुपसर्गे इति पक्षः अपि न स्वीकृतः अस्ति अत्र, इत्येव सम्यगेव वदन् अस्ति दीक्षितः। सुम्मात्रे यथा स्यात् इत्येव पक्षः स्वीकृतः अस्ति, नाम सुबन्ते उपपदे, तत् सुबन्तं तर्हि किमपि वा भवतु, किमपि वा भवतु इत्यस्य कः आशयः, उपसर्गं वा भवतु अनुपसर्गं वा भवतु। अस्तु, तर्हि भाष्येण तदेव ज्ञायते, एतद् वार्तिकं तु पृथक्तया भाष्ये नास्ति, तत्तु सत्यम्,
किं वार्तिकम्? हा, उत्पत्तिभ्याम् आङि सर्तेरुपसङ्ख्यानम् इति तु नास्ति। हा, एतानि उदासारिण्यः प्रत्यासारिण्यः इति प्रयोगः तु भाष्ये प्रदर्शितः अस्ति, परन्तु तदर्थम् आम् एतत् पृथक्तया वार्तिकं न रचितम् अस्ति। अपि च तत्र सुम् मात्रे नाम सुबन्ते उपपदे एव एतद् विवेचनम् अस्ति। सुबन्ते उपपदे एव एषः णिनिः भवतु, सः उपसर्गः वा भवतु अनुपसर्गो वा भवतु इति अत्र कथनस्य अभिप्रायः अस्ति। एतदस्ति। तर्हि प्रसिद्धश्चोपसर्गे णिनिः नाम णिनि प्रत्ययः तु उपसर्गे सत्यपि प्रसिद्धः अस्ति। तत्र प्रयोगान् दर्शयति भट्टोजीदीक्षितः। स बभूव उपजीविनां, पश्यन्तु, उपजीविनाम् उपसर्गपूर्वकात् जीवधातोः णिनि प्रत्ययः अस्ति। अतः उपजीवी उपजीविनौ उपजीविनः षष्ठी बहुवचने उपजीविनाम् इति प्रयोगः साधितः अस्ति। एवमेव काव्ये कुत्रचित् अनुयायी शब्दः दृश्यते। अनुपसर्गपूर्वकः या धातोः णिनि प्रत्यये अनुयायी अनुयायिनौ अनुयायिनः इति रूपम् अपि दृश्यते। पतत्यधो धाम विसारि वि उपसर्गपूर्वक सृ धातोः णिनि प्रत्यये विसारि इति प्रयोगः दृश्यते। न वञ्चनीयः प्रभवः अनुजीविभिः, अनुजीविभिः प्रभवः न वञ्चनीयः। हाँ, तर्हि अनुपसर्गपूर्वक जीव धातोः णिनिः अत्रापि दृश्यते। अतः प्रयोगः बहवः सन्ति। अतः उपसर्गाणां सूत्राणां निषेधः करणीयः इति नास्ति। अथ एतेन सूत्रेण उपसर्गे उपपदे सत्यपि अनुपसर्गे उपपदे सत्यपि णिनि प्रत्ययः भवति इति भट्टोजीदीक्षितस्य भाष्यसम्मतः एव विषयः अस्ति। अतः भाष्ये अपि अस्माभिः दृष्टं, तत्र अयमेव सिद्धान्तः प्रकटितः अस्ति, उपसर्गोऽपि भवतु अनुपसर्गोऽपि भवतु एव। अवगम्यते वा मन्ये? आम् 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 आचार्य। सम्यक्। तर्हि इतः सम्यक् कानिचन सम्यक्। वार्तिकानि सन्ति, तानि वार्तिकानि वयम् अग्रिमकक्षायां पठिष्यामः। एतं विषयं किञ्चित् चिन्तयित्वा आगच्छन्तु। अस्तु अस्तु आचार्य। अस्तु, कश्चन प्रश्नः? न न। भवतु, तर्हि मङ्गलाचरणं कुरु। क्षमता महोदय, समयम् अहं विस्मृतवती। चिन्ता मास्तु मान्ये, ध्वनिमुद्रणं लप्स्यते, तत् श्रूयेत। आम्। ॐ श्रौत्रार्हन्ति चणैर्मुन्नैर्महर्षिभिरहर्दिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तु प्रपञ्चमाध्यायवर्धिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदीत्याख्यस्य ग्रन्थस्य कृदन्तप्रकरणस्यास्य षट्षष्टितमः पाठः सम्पन्नतामगात्। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः शुभदिनं, नमो नमः।